Namaskaram. Welcome to our channel Life Valley. Today we are doing remaining recap. So let's start the recaps. Shri Rama Rama Rameti Rame Rame Manorame Sahasranama Tattulyam Rama Nama Varanane Vasudeva Sudam Devam कंसचाणूर्मर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् आरोगता अजाड्यं वाक्पटुत्वं च हनुमस्मरणात् भवेत् या देवी सर्वभूतेषु शक्ति रूपेण संस्थिता नमस्तस्याय नमो नमः ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्. Thank you. If you like the video, please subscribe. Tomorrow we'll learn use Sloka.